इस कार्यक्रम के पुण्यार्चक हैं श्री 1008 श्री दिगंबर जैन ज्ञानोदय महाअतिशयकारी तीर्थ क्षेत्र नारेली, अजमेर, राजस्थान। नारेली में भी ऑनलाइन शांत धर्म। नारेली का चांदखेड़ी, तो नारेली सब। नारेली के भगवान ही, वो तो एक चीज ऐसी है कि ऑनलाइन तो क्या, उसका तो मन से भी ध्यान करोगे तो भी तुम्हारा बेड़ा पार है। ज्ञानोदय तीर्थ में स्थित जो मुनिसुव्रत नाथ भगवान है, उनका तो शक्ति ऐसी है, विश्व की पहले सबसे बड़ी एनर्जी, सबसे बड़ी ताकत उसमें है। उसका तो स्वयं शांति धारा करता तो धन्य है, यदि वो ऑनलाइन भेज के करवाता है तो भी उतनी भागीदार है, और यदि मन से भी ध्यान करता है तो भी उस मूर्ति की इतनी शक्ति है कि मन से ध्यान करने के लिए वह मूर्ति उस भक्तांबर के श्लोक को सत्य करती है कि हे भगवान, तत्संग कथापि जगताम दुरतानि अंतिम। आपका स्मरण तो ठीक रहा, आपका नाम और आपका कथा का स्मरण करते ही पापों का क्षय हो जाता है। ऐसी वो ज्ञानोदय स्थित मुनि सुब्रत नाथ भगवान की है। अभी उसका भी प्रश्न आया था कि वहां की मूर्ति में आज भी लोग ऑनलाइन कर रहे हैं। मिश्री बाबू ने विकास के पास समाचार भेजा कि ऐसी आज भी इस स्थिति में, ऐसे लॉकडाउन के अंदर एक दिन भी ऐसा नहीं गया जब वहां पर शांति धारा मुनि सुब्रत के लोग नहीं कर रहे हो। जब मैंने कहा क्यों नहीं करेंगे, वो मूर्ति ही ऐसी विपदाओं के लिए तो है। तभी तो मैंने उस मूर्ति को जब मिला था तो सारे भारत से कहा था एक अलौकिक शक्ति मिली है जो सारे भारत के लिए एक संजीवनी बूटी का काम करे। आप सभी की तरफ से देवाधिदेव 1008 श्री शांतिनाथ श्री कुंथुनाथ श्रीनाथ भगवान सहित समस्त जिन भगवान सहित देवाधिदेव विघ्न हर मुनिनाथ भगवान के चरणों में नमोस्तु नमोस्तु नमोस्तु। आचार्य परमेष्टि गुरुवर श्री विद्यासागर जी महामनराज के चरणों में बारंबार नमोस्तु नमोस्तु नमोस्तु। ज्ञानोदय क्षेत्र व्यापक श्रमण श्री सुधा सागर जी महामनराज के चरणों में आप सभी की ओर से बारंबार नमोस्तु, मेरी ओर से नमोस्तु नमोस्तु। ज्ञानोदय तीर्थ क्षेत्र पर जिन्हें भी शांति धारा करनी हो, करानी हो, ऑनलाइन के माध्यम से या ऑफलाइन स्वयं आकर के, तो ज्ञानोदय तीर्थ क्षेत्र आप सभी के लिए खुला हुआ है। आप आएँ और ज्ञानोदय में महाशांति धारा और अभिषेक आदि पूजन विधान करने का सौभाग्य ले सकते हैं। ऐसे महामहोत्सव में आप जरूर पधारें प्रतिदिन के, क्योंकि ज्ञानोदय तीर्थ क्षेत्र में प्रतिदिन ही महामहोत्सव है। 108 कलशों से अभिषेक और महाशांति धारा। आप सबका जीवन मंगलकारी बने, यही भावना करता हूँ। ऑनलाइन जिन्हें करना मात्र 11,000 की राशि के माध्यम से आप शांति धारा करा सकते हैं, और मूल नायक भगवान की शांति धारा 1,11,000 की राशि के माध्यम से 108 कलशों के साथ करा सकते हैं। हमारे ज्ञानोदय तीर्थ क्षेत्र में प्रतिदिन महाशांति धारा करने का सौभाग्य पूरे वर्ष के लिए जिन्हें प्राप्त हुआ, श्रावक श्रेष्ठ श्रीमान सुभाष जी, श्रीमती सरोज, रेणु, अंजलि, आरती, आरव, कुमम, कमल, सचदेवा, सानवी, आदित्य प्रधान परिवार, सोनीपत पूरे परिवार के लिए बहुत बहुत मंगल भावना और शुभकामना। आज जिन्होंने महाशांति धारा करने का सौभाग्य प्राप्त किया, उन परिवारों के नाम श्रावक श्रेष्ठ श्रीमान कमलेश जी जैन, कोरोना रोग निवारणार्थम शीघ्र स्वास्थ्य लाभ की भावना करता हूँ। कमलेश जी के स्वास्थ्य की मंगल भावना। नेमीचंद जी, सुहागरानी, अंजू जी, सुनील जी, ताराचंद जी, पूजा जी, वर्षा जी, रितेश जी, पारस जी, वासादही बेगमगंज पूरे परिवार के लिए बहुत बहुत मंगल भावना और शुभकामना। शीघ्र स्वास्थ्य लाभ की कामना करता हूं। समस्त परिवार शीघ्र स्वास्थ्य को प्राप्त करे और कमलेश जी के लिए शीघ्र स्वास्थ्य की मंगल भावना। श्रेष्ठी प्रकाश चंद जी जैन के लिए भी स्वास्थ्य की मंगल भावना, शीघ्र स्वास्थ्य लाभ। प्रकाश चंद जी, श्रीमती श्वेता जी, परियोजित समस्त परिवार स्वस्थता के साथ रहे। अनिकेत, कमला जैन, भोपाल निवासना समस्त परिवार के लिए मंगल भावना। श्रीमती कमलेश मातेश्वरी भी स्वस्थ रहें, पूरे परिवार स्वस्थता के साथ रहे, समस्त प्रकार के रोग से दूर रहे, यही भावना करते दोनों परिवार के लिए बहुत बहुत मंगल भावना और शुभकामना। जय कुमार जी, एस जी जैन भनाई आरोग्यार्थम, प्रभा गोटी जी, प्रशांत जी, बागेश जी, पांडुना आरोग्यार्थम, समस्त प्रकार के रोग निवारणार्थम, कोरोना रोग निवारणार्थम। वीरसेन जी, अनीता जी, दिल्ली समस्त परिवार के लिए स्वास्थ्य की विशेष मंगल भावना करता हूँ। वीरसेन अनीता जी के लिए। सत्यवती जी, सफीदो मंडी आरोग्यार्थम स्वास्थ्यार्थम। सुशीला जी, सफीद मंडी आरोग्यार्थम स्वास्थ्यार्थम। मधु पाटनी वाइफ ऑफ श्री अतुल जी पाटनी अजमेर आरोग्यार्थम स्वास्थ्य लाभार्थम। लीना जैन, श्रीमान सुरेंद्र जी जैन, काशलीवाल इंदौर निवासना समस्त परिवार के आरोग्य की विशेष मंगल भावना। प्रतिभा जैन, सोनल जैन, मुजफ्फरनगर निवासना समस्त परिवार के लिए मंगल भावना और शुभकामना प्रेषित करता हूँ। श्रेष्ठ श्रीमान दिनेश जी, अर्पिता जी, अतिथि जी, अभि जी, माणक चंद जी, पुष्पा जी सौगानी, निर्मल जी, इंद्रा जी पटौदी समस्त अर्पित जी, पायल जी परिवार, स्नेहा जी समस्त परिवार के लिए बहुत बहुत मंगल कामना। सार्थक मानसी के लिए बहुत बहुत शुभकामना मंगल भावना। नवजात शिशु सहित प्रोमिला जी, उपासना जी, उदित जी, परी जी, दिल्ली निवासना, नोएडा निवासना समस्त परिवार के लिए शुभकामना। योगेश जी, कल्पना जी, तन्मय जी, प्रियांशी जी जैन, बड़ौदा निवासना पूरे परिवार के लिए बहुत बहुत सारी शुभकामना। भूपत राय मोदी के लिए स्वास्थ्य लाभ की मंगल भावना करता हूँ। शीघ्र स्वास्थ्य लाभ प्राप्त करें। किसी भी प्रकार का जो रोग उनके जीवन में आया है शीघ्र स्वस्थता को प्राप्त हो। संपूर्ण स्वास्थ्य लाभार्थम भूपत राय मोदी, रंजना बहन जी भी मोदी समस्त स्वास्थ्य लाभार्थम। हेतवी जी के लिए भी पूरी पूरी शुभकामना। ख्याति हेमंसा परिवार के लिए भी वंशवती से शुभकामना। विशेष मंगल भावना भूपत राय मोदी और रंजन बहन मोदी के लिए करते हैं कि शीघ्र स्वास्थ्य लाभ प्राप्त करके अपने घर लौटें। इन्हीं भावना के साथ अब अभिषेक की क्रिया प्रारंभ करते हैं। आप सबका जीवन मंगलकारी बने। ह्रीं श्रीं क्लीं ऐं अहं बं मं हं सं तं पं बं बं मं मं हं हं सं सं तं तं पं पं जं जं झिं झिं छिं छिं द्रां द्रां द्रीं द्रीं द्राव द्राव नमोते भगवते श्रीमते पवित्र जलनिशामति स्वाहा। तीर्थोत्तम वैनिरे क्षीरवादिरूपिकै स्नापयामि स जन्मात्मान जिनान् सर्वादि सिद्धिदान्। ॐ दृश्य विश्वादि वीरान्ता जले निस्माप्यामिति स्वाहा। ॐ दृश्य विश्वादि वीरान्ताञ्जले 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 निस्माप्यामिति स्वाहा। सकल भुवननाथं तं जिनेन्द्रं सुरेन्द्रे रविसवितमाप्तं स्नापकं स्नापयाम इति बन्धुवारा बिन्दिरोकोपनिर्णा प्रवृत्ति विभातं भुक्ति सन्भुक्ति लक्ष्मी। ॐ दृश्य विश्वादि वीरान्तान् जले निस्माप्यामिति स्वाहा। ॐ दृश्य विश्वादि वीरान्तान् जले निस्माप्यामिति स्वाहा। ॐ रं सुंदर शरीर विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले स्वाहा। ॐ रं सुगंधित बप्पू विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ शीत रहित विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ मलमूत्र रहित विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ हितमित वचन सहित विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ रं अतुल बल विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ शीत रक्त विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ अष्टाधिक सहस्र लक्षण विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ समचतुर संस्थान विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ वज्र विषमनाशन विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ सुभिक्षता विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ आकाश गमन विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ चतुर्मुख विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ दया दृष्टि विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ उपसर्ग रहित विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ कबलाहर रहित विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ संपूर्ण कला विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ नख केश वृद्धि रहित विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ अपलक दृष्टि विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ छाया रहित विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ सर्वभाषा विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ नति भाव विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ रं दशा निर्मलता विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ रं निर्मल आकाश विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ सर्व ऋतु फल विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ रं निर्मल भूमि विशेषण युक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। प्रज्ञा श्रमणत्व बुद्धिरिक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। प्रत्येक बुद्धिरिक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। बाधित बुद्धिरिक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। अणिमा विख्या रिद्धिक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। महिमा विख्या रिद्धिक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ॐ रं लघ्मा विख्या रिद्धिक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। कर्मा विख्या रिद्धिक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। प्राप्ति विख्या रिद्धिक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। प्राप्तकम विख्या रिद्धिक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। सत्व विख्या रिद्धिक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। वसित्व विख्या रिद्धिक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। प्रतिघात विख्या रिद्धिक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। अंतर्ध्यान विख्या रिद्धिक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। काम रूप विख्या रिद्धिक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। नमस्तलगामी चरण क्रिया रिद्धिक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ओम रं जल चरण क्रिया रिद्धिक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। ओम जंघा चरण क्रिया रिद्धिक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। फल पुष्पत्त चरण क्रिया रिद्धिक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। जले निस्माप्ति स्वाहा। अग्नि धूम चरण क्रिया रिद्धिक्त श्री मुनिस्नाथ जिनेन्द्राय नमः। नमः। जलनिस्वांति स्वाहा। मेघधारा चरण क्रियारिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति स्वाहा। तंतु चरण क्रियारिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति स्वाहा। ओम रम ज्योतिष चरण क्रियारिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति स्वाहा। ओम रम मरुत चरण क्रियारिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति स्वाहा। ओम रम उग्रतपरिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति स्वाहा। ओम रम दीप्तपरिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति स्वाहा। ओम रम तप्तपरिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति स्वाहा। ओम रम महातपारिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति स्वाहा। ओम रम घोर तपारिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति ओम स्वाहा। रम घोर पराक्रम तपारिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति ओम स्वाहा। रम अघोर ब्रह्मचर्य तपारिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति ओम स्वाहा। रम त्रियुग परिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति ओम स्वाहा। रम आमस सदरिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति ओम स्वाहा। रम खल्ल सदरिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति ओम स्वाहा। रम जल्ल सदरिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति ओम स्वाहा। रम मल्ल सदरिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति ओम स्वाहा। रम विप्र सदरिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति स्वाहा। ओम रम सर्व सदरिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति स्वाहा। ओम रम मुख निर्विसरिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति स्वाहा। ओम रम दृष्टि निर्विसरिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति स्वाहा। ओम रम आसी विसरिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति स्वाहा। ओम रम दृष्टि विसरिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति स्वाहा। ओम रम क्षीर श्राव ऋषिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति स्वाहा। ओम रम मधुश्राव ऋषिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति स्वाहा। ओम रम अमृत श्राव ऋषिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति स्वाहा। ओम रम सर्पिश्राव ऋषिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति स्वाहा। ओम रम अक्षिण महानस ऋषिद्युक्त समस्नाजिनेन्द्राय नमः। जलनिस्वांति स्वाहा। ओम रम अक्षिण महालय ऋषिद्युक्त समस्नाजिनेन्द्राय जलनिस्वांति नमः। स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं सं तं पं बं बं मं मं हं हं सं सं तं तं पं पं झं झं झिं झिं छिं छिं द्रां द्रां द्रीं द्रीं द्रावै द्रावै नमो रते भगवते श्रीमते। ओम ह्रीं क्रौं मं पापं खंडय खंडय जय जय दय दय पच पच पाचय पाचय नमो रते भगवते श्रीमते। ठाडास्माकं परम पूज्य आचार्य श्रेष्ठ गुरुवर श्री विद्यासागर जी महामनिंद्र आरोग्यार्थम समस्त आदिवादी बाधा निवारणार्थम परम पूज्य न्यापक समर्थ श्री समय सागर जी योग सागर जी नियम सागर जी सुधा सागर जी समता सागर प्रमाण सागर जी समस्त मुनिराजा आरोग्यार्थम भारत में जितने आचार्य मुनि आर्य संघ आरोग्यार्थम आचार्य श्री पुलक सागर जी महाराज करोना रोग निवारणार्थम शीघ्र स्वास्थ्य लाभार्थम इन्हीं भावना के साथ श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं कार्य सिद्धार्थम सर्वविघ्नमार्थम श्रीमद्भगवत अर्ह सर्वक परमेष्टि परम पवित्राय नमो नमः। समस्त शांतिहारता पर श्री शांति भट्टारक पादमत प्रसाद सद्धर्म श्री बलायु आरोग्य ऐश्वर्य विवृद्धिरस्तु सद्धर्म स्वशिष्य परस्वर्गः प्रजन्तु नः। ओम नमरते भगवते श्रीमते श्रीमत्पासिथंकराय श्रीमद्रत्नतरूपाय दिव्य तेजमूर्तये प्रभामंडन मंडिताय दिव्य तेजमूर्तये प्रभामंडन द्वादश गण सहित आनंद चतुर्थ सहिताय शमोसण केवल ज्ञान लक्ष्मी सुविता अष्टादश दोषरताय षट् गुण सहिताय परमेष्टि परम प्रत्यय सम्यक ज्ञान स्वयं सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोकमयी व्याप्ताय सत्य ज्ञानाय सद ब्रह्मण भरत फला मंडल मंडिताय ऋषि आरिका श्रावक श्राविका प्रमुख छत्र संगोप सर्ग विनाशनाय घाति कर्म शंकरा अजरा अस्माकं श्रावक श्रेष्ठ श्रीमान सुभाष चंद जी श्रीमती सरोज रेणु अंजलि आरती आरव कुमम कमल सचदेवा सानवी आदित्य पर सोनीपत पूरे पर मंगल भावना आज की महाशांति धारा करता परिवार श्रावक श्रेष्ठ श्रीमान कमलेश जी जैन करोना रोग निवारणार्थम समस्त प्रकार के रोग निवारणार्थम नेमी चंद जी सुहागरानी अंजू जी सुनील जी ताराचंद जी पूजा जी वर्षा जी रितेश जी पारस जी वासादेही बेगमगंज पूरे परिवार के लिए बहुत बहुत मंगल भावना और शुभकामना शीघ्र स्वास्थ्य लाभार्थम प्रकाशन जी श्वेता जी परियोल जी अनिकेत जी कमला जी भोपाल निवास आरोग्यार्थम प्रकाशन जी श्वेता समस्त परिवार के लिए बहुत बहुत शीघ्र भावना करता हूँ। प्रकाशन जी परियोल जी कमला जी आदि समस्त परिवार के लिए शीघ्र स्वास्थ्य लाभ की भावना करते हैं। भोपाल निवासना समस्त परिवार से BK Jain doctor Manav Jain Sonia Jain Anurag Jain Kushagra Jain Vishu Jain Gangapur city समस्त परिवार के लिए मंगल भावना और शुभकामना। कमल किशोर जी जैन पटेल आरोग्यार्थम समस्त परिवार से जय कुमार जी यश जी जैन भिलाई आरोग्यार्थम प्रभा गोटी प्रशांत वागेश पांडुना समस्त परिवार गोटी परिवार भागेश जी समस्त परिवार पांडुना आरोग्यार्थम बीरसेन जी अनिता जी दिल्ली आरोग्यार्थम सत्यवती जी सफेद मंडू समस्त प्रकार के आरोग्यार्थम सुशीला जी जैन समस्त रोग निवारणार्थम मधु पाटने अतुल पाटने अजमेर आरोग्यार्थम नीला जैन सुरेंद्र कुमार जी कासलीवाल इंदौर निवासना समस्त परिवार से आरोग्यार्थम प्रतिभा जैन सोनल जैन मुजफ्फरनगर पूरे परिवार के लिए बहुत बहुत मंगल भावना और शुभकामना प्रेषित करते हैं कि समस्त परिवार की शुभकामना। जय कुमार यश जैन भिलाई निवासना कोरोना रोग निवारणार्थम श्रेष्ठ श्रीमान दिनेश अर्पिता अदिति अभि माणक चंद जी पुष्पा सोगानी मुंबई निर्मला इंदिरा पाटौती अर्पिता पायल जी श्रेयांश जी समस्त परिवार से श्रेष्ठ सार्थक जैन श्रीमती मानसी जी जैन नवजात शिशु के लिए बहुत बहुत मंगल और शुभकामना। प्रमिला उपासना उदित परी दिल्ली निवासन समस्त परिवार योगेश जी कल्पना जी जैन तन्मय जी जैन प्रियांशी जैन समस्त परिवार बड़ौदा निवासना भूपत राय ए मोदी शीघ्र स्वास्थ्य लाभार्थम समस्त प्रकार के रोग निवारणार्थ भूपत राय जी के लिए बहुत बहुत मंगल भावना करता हूँ। रंजन बहन जी के स्वास्थ्य लाभ की विशेष विशेष मंगल भावना करता हूँ। हेतवी जी के लिए बहुत मंगल भावना। ख्याति हेमंत शाह के वर्ष की विशेष कामना। भूपत राय मोदी और श्रीमती रंजना बहन बी मोदी के लिए भी बहुत बहुत मंगला और शुभकामना के साथ व्याधिम घिनंतु व्याधिम घिनंतु व्याधिम घिनंतु। श्री जिन अभिषेक पूजन अस्माकं सेविकानां सर्व दोष रोग शोक भय पीड़ा विनाशनम भवतु। ओम नमरते भगवते प्रक्षिणा स्थित दोष कर्मशाय दिव्य जमुर्तये नमः। श्री शांतिनाथाय शांतिकराय सर्वविघ्न प्रनाशनाय सर्वरोग विनाशनाय सर्व छत्रभद्र विनाशनाय सर्वरिष्ट शांतिकराय। ओम राम ह्रीं ह्रूं ह्रां अवसनमा मम सर्वविघ्न शांतिं कुरु कुरु मा सतुष्टिं कुरु कुरु मा सपुष्टिं कुरु कुरु स्वाहा। मम कामं रति कामं वदी कामं क्रोधं पापं वैरं च अग्निबाह्य भयं सर्वशत्रु विघ्नं सर्वोपसर्गं सर्वविघ्नं सर्वराजभयं सर्वचोरदुष्टभयं सर्वसिक-सिंहादिभयं सर्वग्रहभयं सर्वदोषव्याधिं डाम्रं च सर्वपरिमन्त्रं सर्वात्मघातं परघातमस्त रोगं च नरमारिं सर्वगजस्सुगो महिष्मारिं सर्वासिद्धान् विक्षत गुलपत्र पुष्प फलमारिं सर्वाष्टमारिं सर्वक्रूर वैताल साक्री डाकनी भयानि सर्ववेदनीयं सर्वमोहिनीयं सर्वास्मारिं अस्माकं समस्त शांतार्था परिवारस्य अशुभ करजन दुःखानि अशुभ करजन दुःखानि अशुभ करजन दुःखानि दुष्ट जन कृतान मंत्र तंत्र दृष्टि मिष्टि छल छिद्र दोषान सर्व दुष्ट देव दानव वीर नर नहसिंह अग्निकृत दोषान अष्टकुलीन नागजनित विषभयानि स्थावर जंगम रसिक सर्पादि कृत दोषान अष्टपद कृत दोषान वर्षपाटन विद्वेषन मोहन वशीकरण दोषान। ओम ह्रीं असभ्य श्री दिगंबर जैन ज्ञानोदय छित नारिलेस्य प्रसिद्धार्थम जगत प्रसिद्धार्थम समस्त निर्वाण कारादि सानंद संपन्नार्थम चक्रम विक्रम सत्य तेजो बल सौर वीर शांति पूरा पूरा सर्जीवानंदनम सर्जनानंदनम भव्यानंदनम गोकुलानंदनम राजानंदनम ग्रामनगर खेट करवट मट्ट पत्तन दोण संभानंदनम सर्वानंदनम कुरु कुरु स्वाहा। यस् सुखम त्रिषु व्याधि वर्षम वर्जितम अभ्यम क्षयम आरोग्यम शस्त्रस्तु विधेयते। श्री शांतिरस्तु तथास्तु जयोस्तु नित्यम आरोग्यमस्तु तथास्तु। अस्माकं श्रावक श्रेष्ठी कमलेश जी जैन कोरोना रोग निवार्थम समस्त प्रकार के रोग निवार्थम नेमी चंद जी सुहागरानी अंजू जी सुनील जी तारा चंद जी पूजा जी वर्षा जी रितेश जी पारा जी बासा देही बेगमगंज पूरे परिवार के लिए बहुत बहुत मंगल भावना और शुभकामना प्रेषित करता हूँ। प्रकाश चंद जी के लिए भी कमला देवी जी के लिए परियोल अनिकेत श्वेता आदि समस्त पूरे परिवार भोपाल निवासन प्रकाश जी श्वेता जी परियोल जी अनिकेत जी कमला जी भोपाल निवासना समस्त परिवार आरोग्यतम समस्त प्रकार से रोग निवारणम बीके जी जैन डॉक्टर मानव जैन सोनिया जैन अनुराग जैन कुशाक जैन विशु जैन गंगापुर सिटी समस्त परिवार के लिए शुभकामना मंगल भावना प्रेषित करते हैं। जय कुमार जी एस जी भिलाई निवासना आरोग्यार्थम प्रभा गोटी प्रशांत गोटी भाग्य जोटी पांडुला निवासना आरोग्यार्थम वीरसेन जी अनिता जी दिल्ली आरोग्यार्थम सत्यवती जी सफेद मंडी आरोग्य समस्त परिवार आरोग्यार्थम सुशीला जी खुशी आदि समस्त परिवार आरोग्यार्थम मधु जी पाटनी शीघ्र स्वास्थ्य लाभार्थम शीघ्र स्वास्थ्य लाभार्थम आरोग्यार्थम लीना जी सुरेंद्र जी कासलीवाल इंदौर निवासना समस्त परिवार आरोग्यार्थम कमल किशोर पटेल आरोग्यार्थम उपस्थित समस्त श्रावकनाम और समस्त दिगंबर जैन समाज भादवर जिनका भी आज जन्मदिन है जिनकी भी आज शादी की सालगिरह है जिनके परिवार में कोई मांगलिक कार्य समस्त परिवार के लिए बहुत बहुत मंगल भावना और प्रेषित करता हूँ। साथ ही साथ किसी भी परिवार में किसी भी तरह के रोगी हों किसी भी प्रकार के उन्हें रोग हो गए हों उन समस्त परिवार के लिए भावना करते हैं शीघ्र स्वास्थ्य लाभार्थम भूपत राय मोदी के लिए विशेष विशेष मंगल रजनाबेन मोदी के लिए भी बहुत बहुत मंगल भावना। सेंकी प्रिंसी आरोग्यार्थम गर्भस्थ शिशु सुरक्षार्थम मोना बिना जैन खूबी जैन भिलाई निवासना आरोग्यार्थम मोना सरज जैन नोएडा निवासना समस्त परिवार आरोग्यार्थम समस्त परिवार की बाधा निवारणार्थम लीना सुरेंद्र कासलीवाल इंदौर निवासना आरोग्यार्थम सुरेंद्र रहली आरोग्यार्थम उप जय कुमार जैन एस जी भिलाई निवासना आरोग्यार्थम समस्त उपस्थित श्रावक श्रवण समस्त दिगंबर जैन समाज भारत तुष्टिरस्तु तुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुल गोत्र धन्धानि सदा सन्तु सद्धर्म श्रीवलायु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्लीं ऐं मर्मस्य अवसनाद् विद्यायण वरिन्ताणं रौं सर्वशान्तिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं मर्मस्य अवसनाद् विद्यायण वरिन्ताणं रौं सर्वशान्तिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं बड़े बाबा अरहम नमः। ओम ह्रीं श्रीं क्लीं ऐं बड़े बाबा अरहम नमः। ओम ह्रीं श्रीं क्लीं ऐं बड़े बाबा अरहम नमः। ओम ह्रीं जगत शांति कराय श्री शांतिनाथन सर्वपद्रव शांतिं कुरु कुरु स्वाहा। ओम ह्रीं जगत शांति कराय श्री शांतिनाथन सर्वपद्रव शांतिं कुरु कुरु स्वाहा। ओम ह्रीं जगत शांति कराय श्री शांतिनाथन सर्वपद्रव शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं झीं छीं ग्रौं रक्ष रक्ष रिष्णिवारक मुनिश्वतनाथाय नमः। ओम ह्रीं श्रीं झीं छीं ग्रौं रक्ष रक्ष रिष्णिवारक मुनिश्वतनाथाय नमः। ओम ह्रीं श्रीं झीं छीं ग्रौं रक्ष रक्ष रिष्णिवारक मुनिश्वतनाथाय नमः। आयुर्वल्ली विलासं सकल सुख फलित रसनल्पं धीरं वीरं शरीरं। सत्कीर्तिं सिद्धिं वृद्धिं समृद्धि प्रतुच्चै प्रतापं कान्तिं शान्तिं समाधि वृत्तता जगत्मां उत्तमां शान्तिधारा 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 सम्पूजकानां प्रतिपालकनामितीन्द्र समान तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञः करोतु शान्ति भगवत् जिनेन्द्र करोतु शान्ति भगवत् जिनेन्द्र करोतु शान्ति भगवत् जिनेन्द्र। ओम बृहस्पति छत्रात्रयं स्थापयामि। ओम बृहस्पति चामृद्यं स्थापयामि। इस कार्यक्रम के पुण्यार्चक थे श्री 1008 श्री दिगंबर जैन ज्ञानोदय महाअतिशयकारी तीर्थ क्षेत्र नारेली अजमेर राजस्थान।